विश्वे देवा वसवो रक्षाते ममुतादित्या जागृत यूयमस्मिन् मे मंसनाभिरुदवान्यनाभिर्मे मं प्रापत्पौरुषे यो वधो यः एवो देवाः पितरो ये च पुत्राः स चेतसो मे शृणुतेदमुक्तम् सर्वेभ्यो वः परीददाम्येदं स्वस्त्येनं जरसेवहाथ ये देवादिविष्ठये पृथिव्यां ये अन्तरिक्ष ओषाधीषु पशुष्वाप्सु वा अन्तः ते कृणुत जरसमायुरस्मै शतमन्यान् परीवृणक्तु मृत्यून् येषां प्रयाजा उतवानुयाजा हुतभागा अहुतादश्च देवाः येषां वः पञ्चः प्रदिशो विभक्तास्तान्वो अस्मै सत्र सदः कृणोमि विश्वे देवा वसवो रक्षाते ममुतादित्या जागृत यूयमस्मिन् मे मंसनाभिरुदवान्यनाभिर्मे मं प्रापत्पौरुषे यो वधो यः एवो देवाः पितरो ये च पुत्राः स चेतसो मे शृणुतेदमुक्तम् सर्वेभ्यो वः परीददाम्येदं स्वस्त्येनं जरसेवहाथ ये देवादिविष्ठये पृथिव्यां ये अन्तरिक्ष ओषाधीषु पशुष्वाप्सु वा अन्तः ते कृणुत जरसमायुरस्मै शतमन्यान् परीवृणक्तु मृत्यून् येषां प्रयाजा उतवानुयाजा हुतभागा अहुतादश्च देवाः येषां वः पञ्च प्रदिशो विभक्तास्तान्वो अस्मै सत्र सदः कृणोमि विश्वे देवा वसवो रक्षाते ममुतादित्या जागृत यूयमस्मिन् मे मंसनाभिरुदवान्यनाभिर्मे मं प्रापत्पौरुषे यो वधो यः एवो देवाः पितरो ये च पुत्राः स चेतसो मे शृणुतेदमुक्तम् सर्वेभ्यो वः परीददाम्येदं स्वस्त्येनं जरसेवहाथ ये देवादिविष्ठये पृथिव्यां ये अन्तरिक्ष ओषाधीषु पशुष्वाप्सु वा अन्तः ते कृणुत जरसमायुरस्मै शतमन्यान् परीवृणक्तु मृत्यून् येषां प्रयाजा उतवानुयाजा हुतभागा अहुतादश्च देवाः येषां वः पञ्च प्रदिशो विभक्तास्तान्वो अस्मै सत्र सदः कृणोमि विश्वे देवा वसवो रक्षाते ममुतादित्या जागृत यूयमस्मिन् मे मंसनाभिरुदवान्यनाभिर्मे मं प्रापत्पौरुषे यो वधो यः एवो देवाः पितरो ये च पुत्राः स चेतसो मे शृणुतेदमुक्तम् सर्वेभ्यो वः परीददाम्येदं स्वस्त्येनं जरसेवहाथ ये देवादिविष्ठये पृथिव्यां ये अन्तरिक्ष ओषाधीषु पशुष्वाप्सु वा अन्तः ते कृणुत जरसमायुरस्मै शतमन्यान् परीवृणक्तु मृत्यून् येषां प्रयाजा उतवानुयाजा हुतभागा अहुतादश्च देवाः येषां वः पञ्च प्रदिशो विभक्तास्तान्वो अस्मै सत्र सदः कृणोमि विश्वे देवा वसवो रक्षाते ममुतादित्या जागृत यूयमस्मिन् मे मंसनाभिरुदवान्यनाभिर्मे मं प्रापत्पौरुषे यो वधो यः एवो देवाः पितरो ये च पुत्राः स चेतसो मे शृणुतेदमुक्तम् सर्वेभ्यो वः परीददाम्येदं स्वस्त्येनं जरसेवहाथ
ये देवादिविष्ठये पृथिव्यां ये अन्तरिक्ष ओषाधीषु पशुष्वाप्सु वा अन्तः ते कृणुत जरसमायुरस्मै शतमन्यान् परीवृणक्तु मृत्युन येषां प्रयाजा उतवानुयाजा हुतभागा अहुतादश्च देवाः येषां वः पञ्च प्रदिशो विभक्तास्तान्वो अस्मै सत्र सदः कृणोमि यज्ञानश्रेष्ठतमं कर्म